श्रीमन्नारायणीयम् अथ षष्ठस्कन्धः। अजामिलोपाख्यानः। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्म पथान् गृहाश्रमी गुरोर्गिरा कानन मेद्य दृष्टवान् सुदृष्टशीलाम् उलटां मताकुलाम् स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्मभृत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः दधौ भवन्नाम युते सुते रतिम् समृत्युकाले यमराज किङ्करान् भयङ्करान् स्त्रीनभिलक्षयन् भिया पुरामनाक्त्वत् स्मृतिवासना बला जुहाव नारायण नामकं सुतम् दुराशयस्यापि तदास्य निर्गत त्वदीयनामाचर मात्र वैभवात् पुरोधिपेतुर्भवदीयपार्षदः चतुर्भुजा पीतपटामनोरमाः अमुञ्च सम्भाष्य विकर्षतो भटान् विमुञ्चते त्यारुरुदुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापं निखिलन्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृते विभो दण्डनमस्ति पण्डिताः न निष्कृतिः किं विदितां भवादृशाम् इति प्रभो त्वत्पुरुषामभाषिरे श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति त्वयि इति प्रभो त्वत्पुरुषामभाषिरे अनेन वो जन्मसहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदगृहीन्नाम भयाकुलो हरे इति प्रभो त्वत्पुरुषामभाषिरे नृणामभूद्यापि मुकुन्दकीर्तनम् दहत्यगौगान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधङ्गदान् इति प्रभो त्वत्पुरुषामभाषिरे इतीरितैर्याम्य भटैरपाश्रुते भवत्पटानां च गणेति रोहिते भवस्मृतिं गञ्जन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदन शङ्कितो यमस्त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिक्षदुच्चकैः सदैव वातालयनाथ पाहि माम्। श्रीहरिये नमः। सर्वत्र गोविन्द नाम संकीर्तनम् गोविन्द गोविन्द।